प्रथमः एकांशः ताभिः सहोत्थितं शीघ्रं विमानं प्रेक्ष्य राघवः ऋष्यमूकसमीपे तु वैदेहीं पुनरब्रवीत् दृश्यते असौ महान् सीते सविद्युदीवतो यदः ऋष्यमूको गिरीवरः काञ्चनैर्धातुभिर्वृतः अत्राहं वानरेन्द्रेण सुग्रीवेण समागतः समयश्च कृतः सीते वदार्थं बालिनो मया एषा सा दृश्यते पम्पा नलिनी चित्रकानना त्वया विहीनो यत्राहं वीललापसु दुःखितः अस्यास्तीरे मया दृष्टा शबरी धर्मशालिनी अत्र योजनभावुश्च कबन्धो निहतो मया दृश्यते असौ जनस्थाने श्रीमान् सीते वनस्पतिः जटायुश्च महातेजः तव हेतुर्विलासिनी रावणेन हतो यत्र पक्षिणां प्रवरो वली एतत्तदाश्रं पदमस्माकं वरवर्णिनी पर्णशाला तथा चित्र दृश्यते शुभदर्शने यत्र त्वं राक्षसेन्द्रेण रावणेन रिथाबलात् द्वितीयः एकांशः एषा गोदावरी रम्या प्रसन्नसलिला शुभा अगस्त्यस्याश्रमश्चैव दृश्यते कदलीवृतः अत्रिः कुलपतिर्यत्र सूर्यवैश्वानरोपमः अत्र सीते त्वया दृष्टा तापसी धर्मचारिणी असौ सुतनु शैलेन्द्रः चित्रकूटः प्रकाशते अत्र मम कैकैपुत्रः प्रसादयितुमागतः एषा सा यमुना रम्या दृश्यते चित्रकानना भारद्वाजाश्रमः श्रीमान् दृश्यते चैष मैथिली इयं च दृश्यते गङ्गा पूज्या त्रिपथगा नदी नानाद्विजगणाकीर्णा सम्प्रपुष्पितकानना शृङ्गवेरपुरं चैतद् गुहो यत्र सखा मम एषा सा दृश्यते सीते सर्युर्यूपमालिनी एषा सा दृश्यते शीते राजधानी पितुर्मम अयोध्यां कुरु वैदेही प्रणामं पुनरागता।